नागाधीश्वरविष्ठरां भडभडोत्तम सौररत्नावली भास्वद्दे हलदां दिवाकर्णिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञैश्वरभैरवां कनलयां पद्मावतीं चिन्तये ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच इत्याकर्ण्यपशवदेव्या सदूतो मर्षपूर्वतः समाचष्टसमागम्य दैत्यराजादिविस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यसुराट्ततः सक्रोधः प्राह दैत्यानामधिबन्धुं प्रलोचनं हे धूम्रालोचनाशुध्वंससैन्यपरिवारतः तामानजबलाद्दुष्टाङ्केशाकर्षणविह्वलाम् तत्परित्राणतः कश्चिद्यदिवोत्तिष्ठते पुरः सहन्तव्यो प्रोवापयक्षो गन्धर्व एव वा ऋषुरुवाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्यो धूम्रलोचनः वृतश्रेष्ट्या सहस्राणां सुराणां धृतं ययौ सदृष्ट्वा तां ददो देवीं दुहिनाचलसंस्थितां जगादोच्चैः प्रजाहेतिमोलोशुम्भनशुम्भयोः न चेत्प्रीत्याद्य भवते मद्भरतानमुपैष्यति ततो बलान्न जाम्यशकेशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किञ्चे करोम्यहं ऋषुरुवाच इत्युक्तसोऽभ्यधावत्तापसरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाच्चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसाधकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततोऽधुतसडः कोपात् गुरुद्वानाथं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सतघानमहासुरान् केषाञ्चित्पाटजापासर्खैः कोष्ठानकेसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथगु विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ जरधरुङ्गोष्ठादन्येषान् धृतकेशरः क्षणेन तद्बलं सर्वं क्षयन्नेदं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तपसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं गरुत्सरं देवी केसरिणा ततः चुकोपदैत्याधपतः शुम्भः प्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारदौ तत्र गच्छत गत्वा च सासपानय्यतान् लघु केशेष्वाकृष्य बद्ध्वा वाजिदिव संशजोजिधे तदा शेषाजुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हताजां दुष्टाजां सिंहे च विनिपातते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तापथाम्बिका जय जय मार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी महात्म्ये षष्ठः जगदम्बार्पणमस्तु ओं ध्यानं ध्यायेयो रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं यस्त्रैकाङ्घ्रिं सरोजे शशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमित